ॐ पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्षणनुकुर्याम विश्वं शान्तिसमन्वितम्। नमो नमः। मम नाम भानुप्रकाशः। अहं सान्ड्रोमोन् केन्द्रस्य कार्यकर्ता अस्मि। विश्वसंस्कृतदिनम् अधिकृत्य संस्कृतभारत्या आचर्यमाणे संस्कृतसप्ताहः इति प्रकल्पे भिन्नान् कार्यक्रमान् वयं दृष्टवन्तः एतावत्पर्यन्तम्। अद्य एतस्य प्रकल्पस्य समारोपकार्यक्रमे भवतां सर्वेषां हार्दं स्वागतमस्ति। अस्माकं सौभाग्यं यत् अद्यतनकार्यक्रमे गीताप्रचारद्वारा संस्कृतप्रचारः इति विषयम् अधिकृत्य अस्मान् बोधयितुं श्रीमान् कृपालुः ओगेटी महोदयः आगतः अस्ति। अस्य महोदयस्य परिचयं कारयितुं फ्रीमाण्ट् केन्द्रस्य कार्यकर्त्रीं पद्मप्रिया भगिनीम् आह्वयामि। नमस्ते भगिनी। नमस्ते। श्रीमान् कृपालु महोदयः खड्गपुर ऐऐटि तः 1971-76 अवधौ तन्त्रविद्यां प्राप्तवान्। ततः 28 वर्षाणि यावत् IT साफ्ट्वेर् क्षेत्रे विविधस्तरेषु कार्यं कृतवान्। 50 वर्षवयसि महोदयः उद्योगात् विरमणं कृत्वा संस्कृतस्य अध्ययनम् आरब्धवान्। सौभाग्यवशात् संस्कृतभारत्यां प्रान्तस्तरे 2005 तः 12 पर्यन्तं कार्यदर्शित्वेन सेवां कर्तुम् अवकाशं प्राप्तवान्। तत्पश्चात् सामान्यकार्यकर्तृरूपेण तिष्ठति अयं महोदयः। 2009 तः गीताशिक्षणकेन्द्राणि चालयन् गीतां कण्ठे स्थापयित्वा 2014 तमे वर्षे शृङ्गगिरितः गीताज्ञानयज्ञस्य प्रमाणपत्रं साधितवान्। पुनः 2022 तमे वर्षे मैसूरु दत्तपीठतः अपि उत्तमश्रेण्यां कृतार्थः अभवत् गीताकण्ठस्थीकरणे। एतन्मध्ये सः हैदराबाद् नगरस्थायाः भगवद्गीता फौण्डेशन् इति संस्थायाः गीताचार्यबिरुदं च अलभत। गीता संस्कृतम् इति नाम्ना बृन्दं रचयित्वा गृहेषु गीतापठनं कारयति सः। तथैव मासानां मार्गशीर्षोऽहम् इति नाम्ना मार्गशीर्षमासे गीतासंस्कृतयात्रा इति नाम्ना बृन्देन सह आरम्भे भाग्यनगरे, क्रमशः आन्ध्रराज्ये, अन्ततो गत्वा दक्षिणे देशे, समग्रे च इमां यात्रां कृत्वा सर्वत्र गीतापठने आसक्तः तिष्ठति। एस्नेट् तन्नाम संस्कृतं.net इन् इति एकस्य लघुसंस्कृतबृन्दस्य साहाय्येन अग्रिमस्तरीयं संस्कृतशिक्षणादिकार्यं बहुविधं कारयति सः। तस्य मुख्यकार्यम् अद्यत्वे एकस्य संस्कृतग्रामस्य परिकल्पनम्। तेलङ्गाणाराज्ये यादगिरिगुट्टतः 11 किलोमीटर् दूरे नन्दगोकुलम् इति एकः इस्कान् समुदायः अस्ति। तत्र गुरुकुलपाठशाला अपि चाल्यमाना अस्ति। तं परिसरं संस्कृतमयं कर्तुं प्रयतते अयं 2023 तः तत्रस्थैः जनैः सह। स्वागतं महोदय। नमः। विश्व संस्कृतदिनम् अधिकृत्य अस्माभिः क्रियमाणम् इदं कार्यम् अत्यन्तं मुदावहम्।
गीता संस्कृतम् इति आश्रित्य काचित् चर्चा भवतु इति सूचितः अहं गीताद्वारा संस्कृतस्य प्रसारः इति विषयम् अधिकृत्य किञ्चित् वक्तुम् उत्सहे। संस्कृतभारत्याः आरम्भदिनेषु संस्कृतसम्भाषणपरता केवलं तत्र च दोषोद्घाटनं विना यत्किञ्चित् आरम्भस्तरे जनाः वदन्ति तत्र अस्माकं सर्वतः प्रोत्साहनमेव क्रियते स्म। क्रमशः सम्भाषणतः अग्रे गन्तव्यम् अस्माकं कार्यकर्तृभिः छात्रैः च इति 2008 वर्षे गीतायाः योजनं कृतं संस्कृतभारत्याः ज्येष्ठैः। गीतायाः योजनं इति किम् इति चेत् गीतायाः विश्वसन्देशः इति पृष्ठभूमिः। सर्वेषां मानवानां हिताय गीता प्रवृत्ता इति वयं सर्वे जानीमः। मानवहिताय गीतायाः अध्ययनम् आवश्यकम्, संस्कृतस्य च अध्ययनम् आवश्यकम्। उक्तमेव संस्कृतं संस्कृतिस्तथा इति। भारतस्य प्रतिष्ठे द्वे, तर्हि संस्कृतं किञ्चित् प्राप्तवन्तः वयं संस्कृतिविषये अग्रे नयेम इति चिन्तनं गीताद्वारा इति यद् ज्येष्ठैः चिन्तितं तत् अत्यन्तम् उचितम्। रामायणं, भारतं, वेदाः इत्यादीनि बहूनि सन्ति, परन्तु गीतायाः सर्वत्र प्रचारः पूर्वमेव कृतः। विश्वे बहवः गीतायाः प्रामुख्यं जानन्ति। अतः तस्मिन् सन्दर्भे प्रायः 2009 वर्षे संस्कृतभारत्याः आयामः कल्पितः गीताशिक्षणकेन्द्राणि इति। किञ्चित् अत्यल्पं शुल्कं स्वीकृत्य आरम्भस्तरे सामान्यसंस्कृतपाठनं, तत्परं किञ्चित् व्याकरणपाठनं, तत्परं गीतायाः अध्ययनम् इति 5 पुस्तकानि च निर्मितानि खलु। तथा अस्माकं गीतायात्रा संस्कृतभारतीजनानाम् आरब्धा। आरम्भे अस्माकं क्लेशः आसीत्, यतोहि बहवः कार्यकर्तारः सम्भाषणे समर्थाः, परन्तु गीतायाः पाठने अध्यापने न तथा। अतः प्रायः वर्षद्वयेन वर्षत्रयेण वा अस्माकं तत्र च नैपुण्यं प्राप्तमस्ति, श्रमेण प्राप्तमस्ति। सामर्थ्यनिर्माणं गीतापाठनविषये आवश्यकमासीत्, तद् अस्माभिः क्रमशः प्राप्तं च। मम च गीताभ्यासः तथा एव श्रद्धया आरब्धः। यद्यपि मम बाल्यकाले पिता गीतायाः कण्ठस्थापने किञ्चित् उत्साहं प्रदर्शयति स्म, तथापि मम गीतायात्रा ततः परं न अग्रे नीता। परन्तु संस्कृतभारत्याः
कृपया संस्कृतशिक्षणकेन्द्राणां माध्यमेन मम च गीताभ्यासः सञ्जातः। आरम्भे यदा अहं पाठयामि स्म अस्माकं गीतासंस्कृतकेन्द्रेषु, तथा कण्ठस्थीकरणे च रुचिः उत्पन्ना। आरम्भे तु सम्भाषणसंस्कृतस्य पाठः तथा बहु क्लेशः नासीत् मम, परन्तु समसमये समान्तररीत्या शाङ्करभाष्यस्य परिचयः अपि प्राप्तः। श्लोकोच्चारणपटुता विषये च अस्माभिः बहु अध्ययनं कृतं। तावत्पर्यन्तं सम्भाषणपरता एव, श्लोकानां विषये महती कृषिः नासीत्। एवं श्लोकोच्चारणविषये कथं गीतानां श्लोकानाम् उत्तमम् उच्चारणं भवेत् इति प्रयत्नः बहु अग्रे गतः। समाने समये गीतायाः गृहेषु पठनम् इति अस्माकं प्रान्तस्तरे, हैदराबादनगरे, भाग्यनगरे इति वदामः। अहं तु मूलतः भाग्यनगरीयः। भाग्यनगरे गृहेषु गीतापठनम् इति एकं कार्यं वयम् आरब्धवन्तः। एवं क्रमशः गीतापरीक्षा इति अपि दातव्या। निर्दोषं ये गीतां वदन्ति कण्ठतः, तेषां कृते कुत्र परीक्षाः इति अन्वेषणं कृतम्। तत्र शृङ्गगिरौ गीताज्ञानयज्ञः इति एकः प्रकल्पः। तस्य प्रकल्पस्य आधारेण कण्ठस्थीकरणपरीक्षा अस्ति इति ज्ञात्वा, तदर्थं प्रथमम् अस्माकं सामर्थ्यनिर्माणाय सः प्रयत्नः। सा एका परीक्षा। इतरे के आयामाः गीतायाः अध्यापनं वा कर्तुम् इति चेत्, समाजे बहुविधाः स्पर्धाः भवन्ति स्म, इदानीमपि भवन्ति। पाठशालास्तरे तत्र चिन्मय मिशन् इति जनानां प्रतिवर्षम् एकम् अध्यायं स्वीकृत्य ग्रामस्तरे, राज्यस्तरे, जनपदस्तरे मध्ये तथा अखिलभारतस्तरे च स्पर्धाः सन्ति। तथैव विश्वहिन्दूपरिषदः क्रमशः तिरुमल-तिरुपति देवस्थानजनानां तथैव चिन्नजीयर् स्वामिनां जेट् इति उच्यते, तस्याः संस्थायाः आध्यक्ष्ये मौखिकस्पर्धाः। तदानीं यद्यपि एका संस्था गीतामण्डल इति पुण्यनगरे, पुणे इति उच्यते खलु, पुण्यनगरे एका संस्था, बहु पुरातनसंस्था, तेषामपि कार्यं सम्यक् भवति स्म इति वयं न ज्ञातवन्तः, भाग्यनगरस्थाः वयं।
कथम् इति चेत् यदा 14-द्विसहस्रतमे वर्षे अहम् एकेन मम मित्रेण सह शृङ्गगिरौ परीक्षां दातुं आसम्। तदानीं प्रतिमासं 25 जनाः परीक्षां दातुम् अर्हन्ति। तत्र आवां द्वौ भाग्यनगरतः, 13 जनाः पुण्यनगरतः एकस्याः संस्थायाः एव आसन्। तथा तेषां बहु कार्यम् इति ज्ञातं। क्रमशः गीताविषये एवं भारतस्तरे परिचयः एवं। तदनन्तरम् अचिरादेव मैसूरुदत्तपीठस्य गुरूणां कृपया विश्वे, वस्तुतः अमेरिकादेशे गीतायाः कण्ठस्थीकरणम् इति महता उत्साहेन समारब्धम्। गीतापरिवारः इति, गीतापरिवार इति उच्यते। सापि संस्था महाराष्ट्रदेशसंस्था। ततः च विविधाः आयामाः तैः स्वीकृताः। तेषामपि वर्धनं जातम्। मैसूरुदत्तपीठद्वारा पादपाठः इति अस्माकं अध्ययनावसरे पादपाठः इति क्रमशः 8 अक्षराणां पाठः प्रथमं स्वीक्रियते। तदनन्तरं यदा अभ्यासः जायते तदा पङ्क्तिशः इत्युक्ते 16 अक्षराणां पाठः उच्यते पारायणावसरे। एवं प्रकारेण पारायणसमये एका पङ्क्तिः एकवारम् उच्यते चेत् प्राणायामस्यापि अवसरः भवति। तथा पठितॄणाम् आरोग्यवर्धनमपि जायते। एषा प्रथा अस्माकं ऋषिभिः कल्पिता। अनुष्टुप् छन्दसः पारायणेन उत्तमः प्राणायामः भवति। एवम् अस्तु, तत्र गीतायाः किञ्चित् श्लाघनमेव। परन्तु एवं अवकाशान् दृष्टवन्तः वयं संस्कृतभारत्याः गीताशिक्षणकेन्द्राणां माध्यमेन शिक्षिताः च गीतामाश्रित्य इतोपि बहु प्रचाराय, संस्कृतप्रचाराय अवकाशः विद्यते इति ज्ञातवन्तः। तावता कालस्य प्रभावः सर्वत्र भवत्येव। मोदीवर्यस्य प्रधानमन्त्रित्वं, सः महाशयः विदेशेषु यदा गच्छति स्म, गच्छति इदानीमपि, तदा गीतापुस्तकस्य उपायनं। ततः पूर्वं श्रुतवान् यत् अहं ताज् महल् इति प्रतिमायाः दानं भवति स्म। परन्तु अस्माकं प्रधानमन्त्रिवर्यः गीतायाः पुस्तकस्य प्रदानं करोति। तथा गीतायाः वैशिष्ट्यं च प्रकटयति। पूर्वमेव एषः विषयः बहुभिः संस्कृतिपरैः, मानवता सिद्धिपरैः सः विषयः ज्ञातः एव। एवं बहुविध प्रचारः आरब्धः। तस्मात् गीताम् आश्रित्य प्रथमम् इदानीं पश्यामः, दत्तपीठजनानां बहुत्र सहस्रशः बालाः, युवकाः, केचित् वृद्धाः च उपविश्य बृहत्
मण्डपेषु सभामण्डपेषु उपविश्य अनायासं गीतां गायन्ति इति गिन्नीस् बुक् आफ् वर्ल्ड् रेकार्ड्स् मध्ये अपि भवति। प्रथमं तादृशं वर्षत्रयात् प्रागेव जातं। तदारभ्य बहुत्र क्रियते। एवं बहवः जनाः गीतां कण्ठे स्थापितवन्तः। बालाः, उत्तमाः बालाः तु ग्रहणधारणपटवः भवन्ति। तथा ते सर्वे सन्ति। स्वामिपादाः च संस्कृतस्य अध्ययनं कर्तव्यम् इति सर्वत्र बोधयन्ति। इत्थं संस्कृतप्रचाराय च अवकाशः समृद्धः। वयमपि अस्माकम् एकं लघुवृन्दमस्ति, गीता संस्कृतम् इति नाम्ना। गीता संस्कृतवृन्दस्य च क्रमशः आरम्भे गृहेषु गीतापठनम् इति अवदम् अहम्। ततः केवलं भाग्यनगरे इति न, किञ्चित् दूरम् एकेन यानेन वयं 4-5 जनाः गत्वा विजयवाड़ा इति उच्यते खलु, विजयवाटिका समीपे आन्ध्रप्रदेशे कुत्रचित् तेलुगु राज्ये एवं प्रकारेण क्षम्यतां, गीता संस्कृत यात्रा इति एकं प्रकल्पम् आरब्धवन्तः। तत्र च मासानां मार्गशीर्षोऽहम् इति 10मे अध्याये विभूतियोगे भगवद्वचनमेव। तथा मार्गशीर्षमासे प्रतिदिनं गीतायाः पठनं भवेत् अस्माभिः इति धिया तच्च कल्पयितुम् एवं गीता संस्कृत यात्रा भाग्यनगरे च बहुषु गृहेषु इत्येवम् आरब्धं, यत् क्रमशः भाग्यनगरे अल्पं जातं, परन्तु गीता संस्कृत यात्रा रूपेण अधिकं जातम् इदम्। यदा वयं तत्र सर्वत्र गीतां प्रति प्रेम विद्यते, परन्तु गीतायाः शिक्षणविषये अवकाशाः अधिकाः न दृश्यन्ते समग्रे देशे। कश्चित् संस्थाः कार्यं कुर्वन्ति, तथापि इतोपि गीताप्रचारः बहु वर्धिष्यते। यदा वयं गीता संस्कृत यात्रां कुर्वन्तः दक्षिणदेशपर्यन्तम् अटितवन्तः, तदा चिन्तयन्तु भवन्तः, गुरुवायूरु कृष्णस्य दर्शनार्थं वयं पङ्क्त्याम् आस्म 4-5 जनाः गुरुवायूपुरे। तत्र प्रतीक्षा कर्तव्या भवति, परन्तु तस्मिन् समये वयं किञ्चित् तत्र बेञ्चस् उत्पीठिकाः भवन्ति स्म प्रतीक्षणार्थं। ताः उत्पीठिकाः अधिरुह्य किञ्चिदिव क्रमशः सर्वे इदानीं यथा जनेषु कोलाहलः न स्यात्, तथा क्रमशः वयं 4 सम्यक् गायामः गीतां। ते अभिमानं प्रदर्शयन्ति, इतरे ये प्रतीक्षां कुर्वन्ति ते तदा उत्पीठिकाः अधिरुह्य इतोपि उच्चैः गीतापठनाय अवकाशः भवति स्म। मध्ये मध्ये वयं संस्कृतभारतीजनाः एवं संस्कृतस्य अध्ययनेन गीतायाः अर्थावबोधः सम्यक् भवति। अतः अस्माभिः सर्वैः संस्कृतम् अध्येतव्यम् इत्यादि अपि मध्ये मध्ये किञ्चित्
वदामः, एकम् अध्यायं पठित्वा लघु उपन्यासः शक्यते। तत्र गीतायाः विषये केचित् विचाराः, तथा च संस्कृतविषये, संस्कृतस्य आवश्यकताविषये अपि केचित् विचाराः। आरम्भदिनेषु अस्माकं कार्यकर्तारः संस्कृतस्य प्रचारविषये लोकयानेषु ईदृशं कार्यं कुर्वन्ति स्म। एकः अस्माकं मित्रं पृष्ठतः भूत्वा भोः मित्र इति संस्कृतेन यदा वदति, पुरतः स्थितः अपरः कश्चित् कार्यकर्ता सम्यक् भोः एवम् इत्यादि सम्भाषणेन सर्वान् तत्रस्थान् लोकयानस्थितान् जनान् रञ्जयति स्म। संस्कृतम् इत्थमपि वक्तुं शक्यते इति तत्र परिकल्पनां करोति स्म। अत्र च परन्तु अत्र गुरुवायूरपुरक्षेत्रे संस्कृतस्य प्रचारः किञ्चित् क्लेशाय। अतः संस्कृतस्य विषये अन्यभाषया, हिन्दीभाषया, आङ्ग्लभाषया, वयं तु तेलुगुजनाः, अतः अन्य स्थानीयभाषया वक्तुं न शक्तवन्तः, नो चेत् तथा इत्येवं तत्र संस्कृतस्य अध्ययनाय के उपायाः इति जनाः पृच्छन्ति। तर्हि संस्कृतभारत्याः विषयः तत्र कुत्र नास्ति संस्कृतभारती, इदानीं विश्वे सर्वत्र प्रसृता अस्ति इत्यादि विषयाः पुरतः आयान्ति। एवम् अस्माकं जीवने गीता प्रचारद्वारा संस्कृतस्य प्रचारस्य आधिक्यं साधयितुम् अनेके अवकाशाः भवन्ति। तदर्थम् इदानीं भारते अन्यत्र च वातावरणं सम्यक् निर्मितम्। अन्ततो गत्वा संस्कृतस्य पठनं किमर्थम् इति प्रश्नः उदेति। बहवः जनाः संस्कृतभारतीं प्रति मया उपनिषदः पठनीयाः, मया रामायणं पठनीयं, मया गीता पठनीया इति उद्देशेन आगच्छन्ति इति वयं जानीमः। तेषां जीवने परितोषकल्पनाय सम्भाषणम् अपर्याप्तम्। अतः गीतायाः तत्र उपयोगः सम्यक् भवति। एतावत्पर्यन्तम् एवमस्ति। इतोपि किं कर्तुं शक्नुमः इति चिन्तयेत्। सम्भाषणतः शास्त्रपर्यन्तम् इति अस्माकं यद् ध्येयमस्ति, शास्त्रम् इति किं? सन्ति बहूनि शास्त्राणि, पदवाक्यप्रमाणादीनि। गीता अपि एकम् उत्तमं शास्त्रम्। उक्तं च यत् एकं शास्त्रं देवकीपुत्रगीतम् इति। तथैव 16 अध्याये तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि इति अस्ति। तथैव शास्त्रं तत्र किम् इति गीताशास्त्रम् इति अहं बहुत्र वदामि। गीताशास्त्रं सर्वेषां मानवानां शास्त्रम्। भवतु नाम तत्र मूलशास्त्राणि भिन्नानि, परन्तु गीताशास्त्रं यदि कश्चित् प्राप्नोति तर्हि तस्य पुरुषार्थसाधने महती शक्तिः जायते खलु। तथा
शास्त्रपर्यन्तम् इति तत्र गीतापर्यन्तम् इति चेदपि बहु साध्यते इत्येवं एतावत्पर्यन्तम् अहं किञ्चित् एवम् अन्यच्च अद्यत्वे एतत् क्रियमाणम् इति भवन्तः दृष्टवन्तः स्युः। शिकागो नगरे श्रीकागो नगरे इति अस्माकं दोर्बलप्रभाकरशर्मवर्यः वदति। शिकागो नगरे गतमासे वा मासद्वयपूर्वं वा एकं गीतापठनम् आयोजितं दत्तपीठस्वामिभिः। तत्र तस्मिन् अवसरे गीता टैलेंट शो इति एकः प्रकल्पः कृतः तैः। गीता विषये बहु आयामाः भवितुमर्हन्ति इति तत्र प्रदर्शितं तैः। वयमपि ईदृशम् एकं कुर्मः। उदाहरणार्थं गीतायाः पठनार्थं बहवः सन्ति प्रकाराः। यथा स्वस्तिपाठः इति एकं वृन्दं, गीतापाठकानां वृन्दद्वयम् एकवृन्दं पठति एकां पङ्क्तिम्, अपरं वृन्दम् अपरां पठति इत्येवं पर्यायक्रमेण स्वस्तिपाठः इति तु प्रसिद्धमेव, वयं सर्वे जानीमः। तथैव इदानीं क्रीडाः इति वयं मन्दं पठामः, मध्ये मध्ये वेगं वर्धयामः। बालाः पठन्ति चेत् सन्तोषेण अस्मान् अनुकुर्वन्तु, वेगविषये किञ्चित् शक्यते। तथैव गीतायाः सम्यक् अवगमनार्थं प्रतिपदम् अस्माभिः ज्ञातव्यं खलु। न केवलं गीतायाः सर्वस्य संस्कृतश्लोकस्य अर्थसहित पठनं पदज्ञानेन भवति। तद्वयम् अनुभवे ज्ञातवन्तः एव, अनुभवेन। अस्तु, पदं पदं ज्ञातव्यं, पदचिन्तनं कर्तव्यं। तदर्थं पदपाठः इति एका प्रक्रिया। यथा चिन्तयन्तु, मम पुरतः कश्चित् बालः विद्यते। अहं किं वदामि? धर्मक्षेत्रे इति वदामि। सः वदति कुरुक्षेत्रे समवेताः इति अहं वच्मि। युयुत्सवः, मामकाः, पुनः पाण्डवाः च एव इति तत्र सन्धिज्ञानस्य विषये पठितॄणां श्रोतॄणां च ज्ञानवर्धनं किञ्चित् भवति। इत्येवं पदशः पठनम् इति एका क्रीडा। तथैव अन्त्याक्षरी इत्यादि सर्वत्र भवन्ति एव। इदानीम् अन्तिमेन अक्षरेण आरभ्य अग्रे वक्तव्यं। तत्र बहु स्थानीयनियमाः भवितुमर्हन्ति। एवं गीता टैलेंट शो इति गीता क्रीडाः आरब्धव्याः बहुविधाः। यद्वयं किञ्चित् आरब्धवन्तः ताः एव न खलु क्रीडाः, इतोपि चिन्तयितुं शक्यः। यथा कुत्र अकर्तृत्वभावना, अहं कर्ता नास्मि इति गीतायां कुत्र कुत्र उक्तमस्ति इति वदन्तु इत्यादि अर्थबोधसहितप्रश्नाः अपि भवितुमर्हन्ति। तदा यदि बालाः प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते इति एकत्र। तथैव पुनः प्रकृत्यैव च क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारं स पश्यति इति अन्यत्र अस्ति।
इत्येवं प्रकारेण अर्थबोधसहितं अपि क्रीडाः शक् कुत्र कुत्र किमुक्ते विमुच्यते विमुच्यते अशुभात् विमुच्यते इति कुत्र कुत्र अशुभात् मोक्ष्यते मोक्ष्यस्य वा इत्यादि कुत्र उक्तमस्ति इत्यादि विषयः शक्यते खलु तथा एवमपि अस्माकं कश्चित् अन्यः अपि प्रकल्पः अस्ति तद्विषये किञ्चित् वक्तुम् इच्छामि कुरुक्षेत्रे गीतायाः जन्म जातम् इति वयं सर्वे जानीमः तत्र वयम् अस्माकं गीता संस्कृतवृन्दं वृन्दरूपेण वयं प्रथमवारं 18,200 वर्षे इत्युक्ते 2018 मध्ये प्रथमवारं तत्र कुरुक्षेत्रं गतवन्तः प्रायशः 15 जनाः तत्र गीतां पठितुं तत्र गत्वा महान् आनन्दः जातः अस्य वृक्षस्य अधः कृष्णपरमात्मा अर्जुनम् उपदिष्टवान् इति तत्र किञ्चित् वातावरणम् अस्ति तत्र वयं सर्वे उच्चैः समग्रां गीतां गीतवन्तः तथा बहुभिः क्रियते अद्यत्वे परन्तु तदानीं वयं बहु सन्तोषं प्राप्तवन्तः अस्तु तत्र क्रमशः अस्माकं एकः सुहृद् आन्ध्रदेशीयः सः तत्र गीता भवनस्य निर्माणम् आरब्धम् संवत्सरे द्विवारं 40 दिनानां मण्डलदिनानाम् एकवारं ग्रीष्मसमये पुनश्च शीतकालतः पूर्वं शैत्यं तु तत्र बहु वर्तते तस्मात् हरियाणा राज्ये तस्मात् किञ्चित् पूर्वं वयं तु आन्ध्रजनाः शैत्यम् अधिकं सोढुं न शक्नुमः इति कृत्वा तत्र 40 जनानां मण्डलदिनानां पुनः एवं वर्षे द्विवारम् इति तत्र अस्माकं मित्राणां मेलनं गीतायाः होमादि कार्यक्रमाः अनन्तरं गीतायाः सम्यक् पठनम् एतत् सर्वम् अस्माकं सुहृदा आरब्धमस्ति तदर्थं सः अस्माकं भोजनसदुपायः भवेत् दाक्षिणात्यभोजनम् इत्यादि अपि किञ्चित् विचिन्त्य सः तत्र एकं भवनं निर्मातव्यम् अस्माकमेव भवनं भवेत् इति धिया सः किञ्चित् कार्यम् आरब्धवान् एवं प्रकारेण तत्र गीताभवनं निर्माणे अस्ति यदा अहं गच्छामि तत्र तथैव अस्माकं मित्राणि प्रेषयामि गीतायाः उच्चारणपटुत्वाय संस्कृतस्य अवगमनं शिक्षणम् अत्यन्तम् आवश्यकम् इति तु जानीमः वयं तस्मात् उच्चैः सुष्ठु एकः तत्र प्रतिदिनम् एकः सम्यक् तत्र गीतां गायति चेत् तस्य वृक्षस्य अधः अस्माकं बहु प्रचारः सिद्ध्यति तत्र भवनमपि अस्ति सौकर्यमस्ति भोजनादिसौकर्यमस्ति दाक्षिणात्यानाम् औत्तराहाणां तु अस्ति एव तत्र ग्रामः अपि वर्धमानः अस्ति तत्र किमस्ति कुरुक्षेत्रे सर्वकारपक्षतः निधिः कल्पितः दृश्यते तस्मात् तत्र प्रदर्शनशालाः अपि निर्माणे सन्ति सर्वकारस्य पक्षतः अस्माकमपि वर्धमानमस्ति अचिरादेव परेषां जनानां तत्र वर्धनं भविष्यति यदा वयं प्रथमवारं 18,000
2000तमे वर्षे तत्र गतवन्तः। सः ग्रामः अत्यन्तं कुग्रामः आसीत्, लघुग्रामः, ज्योतिसरः इति नाम तस्य। ज्योतिसरः अत्यन्तम् अल्पमासीत्, ज्योतिसरप्रान्तः अल्पः। इदानीं क्रमशः तत्र बहुवर्धनं पश्यामि। तथा तत्र भूत्वा अहं किं चिन्तयामि, गीतासंस्कृतस्य पक्षतः न केवलं उत्तमं गीतापठनं वृक्षस्य अधः, अपि च शाङ्करभाष्यस्य अध्ययनं, भाष्याणाम् अध्ययनम् अपि कर्तुं शक्यते तत्र। तथा विद्यावातावरणम् अपि अत्यन्तम् उत्तमं परिकल्पयितुं शक्यम्। एतावत्पर्यन्तं प्रायः गतेषु 15 वर्षेषु कण्ठस्थीकरणं, गीताप्रवेशः इति अस्माकं बालानां, युवकानाम् एवं दृश्यते। अग्रिम 20 वर्षेषु विशिष्टं गीतायाः अध्ययनम् अस्माभिः चिन्तनीयम्। संस्कृतमाध्यमेन तत्सर्वं यदि वयं कर्तुं शक्नुमः, अवश्यं शक्नुमः, अवकाशाः दृश्यन्ते, गीतायाः प्राचुर्यं समाजेषु दृश्यते। अतः संस्कृतमाध्यमेन गीतायाः सम्यक् अध्ययनम्, अनन्तरं भाष्याणाम् अध्ययनम्, अध्यापनं च इत्येवं स्वीकृत्य अर्थबोधसहितं गीतायाः प्रचारं यदि वयं चिन्तयामः, तत्र न केवलं गीतायाः प्रचारः, अपि तु संस्कृतप्रचारः अपि समधिकः भवितुं शक्नोति इति अस्माकं प्रयत्नः आवश्यकः एव। अस्माकं यत् विश्वगुरुत्वम् आसीत्, कालप्रभावेण मध्ये किञ्चित् नष्टमस्ति, तद् पुनः सम्प्राप्तुं गीता संस्कृतेन इति यः प्रकल्पः, तत्र अत्यन्तम् उत्तमः, विश्वगुरुत्वं साधयितुम् इत्येवं विनिवेद्य अहं मम वचनेभ्यः विरमामि। नमो नमः। अनेके धन्यवादाः महोदय। समयं स्वीकृत्य अस्मान् बोधयितुम् आगतवान् इति महान् सन्तोषः। भवतः भाषणेन प्रेरिताः वयम् अग्रे सरामः। गीतायाः अध्ययने, संस्कृतप्रचारे च कार्यरताः भवामः। पुनश्च धन्यवादाः। अधुना अहं शान्तिमन्त्रेण इयं कार्यक्रमं समाप्तिं नयामि। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ। श्री गुरुभ्यो नमः। हरिः ॐ।